अद्यतन व्याख्यानस्य यः प्रधानभूतः समेषां यूनां यः प्रेरणाभूतः कठिन ग्रंथ पंक्ति पंकिल समुद्घाटन चतुरान आचार्यान अस्मद् ज्येष्ठान वयस्यान डॉक्टर नंदिघोष महापात्र वर्यान अनुरुंधे स्व ज्ञान पीयूषेण अस्मान परिप्लाव्य अस्मान सर्वान कृतार्थेन तु शून्यवाद भाषण पुरस्सरम आचार्याः नंदिघोष महापात्र वर्याः। ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरः गुरुस्साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। वैभवमान्याः गुणगणाग्रगण्याः विद्वत्परिण्याः ज्येष्ठाः श्रेष्ठाः वरिष्ठाः स्वनामधन्याः विद्वांसः, अस्यां व्याख्यानमालायां समुपस्थिताः अस्य कार्यक्रमस्य मूर्धन्यभूताः सभापतयः अध्यक्षाः अस्माकं समेषामपि पूज्याः उत्कलस्य वरपुत्राः आचार्याः हरे कृष्ण शतपति महोदयाः इस विश्वविद्यालयस्य कुलपतयः तेषां कृते भूयांसि नमांसि। मद गुरुचरणः वेदांत विद्या विद्योतितांतः करणः प्राच्य पाश्चात्य उभय विद्यानिपुणाः आचार्याः मम पितृकल्पाः सुकांत कुमार सेनापति महोदयः कार्यक्रमस्य प्रेरकाः सत्प्रेरकाः प्राप्त राष्ट्रपति पुरस्कार भाजः आचार्याः बुद्धेश्वर षडंगी महोदयः तिरुपतिस्थ केंद्रीय संस्कृत विश्वविद्यालयस्य राष्ट्रीय संस्कृत विश्वविद्यालयस्य आचार्याः काव्य तत्त्व मर्मज्ञाः आचार्याः सत्यनारायण आचार्य महोदयः शब्द शास्त्र विशारदाः युवानः विद्वांसः आचार्याः प्रियप्रत आचार्य महोदयः अन्ये च सर्वेपि विद्वांसः विदुष्यश्च प्रणति पुरस्सरं बोधोक्त शून्यवादं शून्यवाद इति विषयं उररीकृत्य किञ्चित् तत्र निवेदयिष्ये। तत्र जानन्ति भवन्तः बोधदर्शनस्य उत्पत्तिः कथम् अभूत्। भगवान बुद्धस्य जन्मनः आरभ्य बोधिसत्व प्राप्ति पर्यन्तं यदा भगवतः बुद्धस्य बोधिसत्व प्राप्तिर अभूत् ततः परं तत्र बौद्धदर्शनस्य प्रचारार्थं तस्य ज्ञानस्य प्रचारार्थं अधिगत विद्यायाः प्राप्त विद्यायाः प्रचारार्थं भगवान बुद्धः तत्र स्वशिष्यान् तत्र उपदिदेश। भारतीय दर्शन परंपरायां नास्तिक दर्शन संप्रदाये मुख्यतः दर्शन त्रयं विशिष्टं स्थानम् आवहन्ति बौद्ध दर्शनं जैन दर्शनं चार्वाक दर्शनं चेति। तत्र तत्व निरूपण दृष्ट्या यदि पश्यामः तर्कदृष्ट्या यदि पश्यामः तर्हि दर्शनस्य अत्यन्तं तत्र महत्वपूर्णं स्थानं तत्र विद्यते। भगवता बुद्धेनोपदिष्टमिदं दर्शनं अतः बोधदर्शनं मुण्डे मुण्डे मतिर्भिन्ना इति न्यायेन भगवद् उपदेशाः चतुर्भिः प्रकारैः विभक्ताः। तत्र एव चत्वारः संप्रदायाः प्रवर्तिताः सौत्रान्तिकबोधसम्प्रदायः वैभाषिकबोधसम्प्रदायः योगाचारबोधसम्प्रदायः माध्यमिकयोगसम्प्रदायश्चेति। यद्यप्येतेषां समेषां चतुर्णामपि संप्रदायानां केषुचित्
सिद्धान्तेषु विचारसाम्यं दृश्यते तथापि परस्परं अत्यन्तं मतभेदोपि दृश्यते। तदुक्तं एकेनैव श्लोकेन वदामि मुख्यो माध्यमिको विवर्तमखिलं शून्यस्य मेने जगत् योगाचार मते तु सन्ति मतयस्तासां विवर्तोखिलः अर्थोस्ति क्षणिकस्त्वसापुनुमितो बुद्ध्येति सौत्रान्तिकः प्रत्यक्षं क्षणभंगुरं च सकलं वैभाषिको भासते इति। अत्र एतेषां चतुर्णां संप्रदायानां सामान्य परिचयः अत्र प्रदत्तः वर्तते। सौत्रान्तिक संप्रदाये तत्र सौत्रान्तिक मते बाह्यार्थान्मयवादः स्वीक्रियते। एतदनुसारेण इंद्रिय ज्ञानगम्य तत्र बाह्य पदार्थाः इंद्रिय ज्ञानगम्याः न भवन्ति, यतो हि पदार्थाः क्षणिकाः भवन्ति। इंद्रियार्थ सन्निकर्षकाले ज्ञानानुभवकाले च पदार्थाः परिवर्तिता एव जायन्ते। अतएव तस्मिन् क्षणे पदार्थान्तरमेव अभिमुखं भवति। एवं बाह्य पदार्थानां सत्ता तत्र प्रत्यक्षगम्या नास्ति, अनुमानेनैव तद्विज्ञाप्यते। अतएव अयमेव सिद्धान्त बाह्यार्थानुमेयवादः इति उच्यते। वैभाषिकसम्प्रदायस्य मतमस्ति यद् वैभाषिकसम्प्रदायमतानुसारेण इन्द्रियजन्यज्ञानमयस्य बाह्यजगतो मिथ्यात्वं नैव भवितुमर्हति। आन्तरतत्त्वस्य मनसोऽपि स्वतन्त्रसत्ता अस्ति। बाह्यपदार्थानां ज्ञानाय इन्द्रियाणाम् आन्तरतत्त्वेन सहयोगस्य च आवश्यकता नास्ति। आन्तरतत्त्वान्यपि बाह्यपदार्थनिरपेक्षं ज्ञानं प्रति कारणीभूतानि भवन्ति। एवम् उभयोः पदार्थयोः स्वतन्त्रसत्ता सिद्ध्यति। योगाचारमतस्य सामान्यपरिचयः, तत्र योगाचारस्य सिद्धान्तः वर्तते विज्ञानवादसिद्धान्तः। विज्ञानवादस्य मतानुसारेण बाह्यसत्तायाः अस्तित्वम् एव स्वीकर्तुं न शक्यते, यतोहि बाह्यजगतः प्रयोजनकाले मनसि निपतितस्य प्रतिबिम्बस्य आधारेणैव तद्विज्ञायते। अत्र प्रतीतेराधारः ज्ञानमस्ति, अतएव ज्ञानम् अथवा विज्ञानम् सत्यम् इति एतेषां मतम्। चित्तं मनस् इत्यादि विज्ञानस्यैव संज्ञा अस्ति। विज्ञानमेव चेतनक्रियासम्बन्धवशात् चित्तमित्युच्यते, मनःक्रियासम्बन्धवशात् मनो इति कथ्यते। विषयग्रहणस्य साधनतया एव विज्ञानमत्र अस्मिन् वादे सिद्ध्यति। तत्र बोधोक्त शून्यवादस्य विषये यदा वयं चर्चां कुर्महे, तत्र आदौ तावद् अयं शून्यवादः कस्य सम्प्रदायस्य इत्युक्ते माध्यमिकसम्प्रदायस्य। अत एव अत्र काश्चन प्रश्नाः तत्र समायान्ति। शून्यवाद तत्र माध्यमिक इति नामकरणस्य याथार्थ्यं तेषां किम्? कः शून्यवादः? शून्यमिति पदेन किं विवक्षितं वर्तते इति। तत्र माध्यमिकनामकरणस्य याथार्थ्यं प्रतिपादयता आचार्यः माधवाचार्येण तत्र सर्वदर्शनसङ्ग्रहे एवम् अभिहितं वर्तते यद् शिष्यास्तावद् योगश्चाचारश्चेति द्विविधं करणीयम्। तत्र अप्राप्तस्यार्थस्य प्राप्तये पर्यनुयोगा योगः, गुरुक्तस्य अर्थस्य अङ्गीकरणम् आचारः, गुरुक्तस्य अङ्गीकरणात् उत्तमः यः गुरुणा यदुक्तं वर्तते तद् अङ्गीकरोति स एव उत्तमशिष्यः, पर्यनुयोगस्य अकरणात् अधमाश्च, अतस्तेषां माध्यमिका इति प्रसिद्धिः। तथास्य अभिप्रायः त्रिविधाः शिष्याः लोके उपलभ्यन्ते। शिष्याणां कोटित्रयं भवितुमर्हति उत्तम मध्यम अधमभेदेन।
भगवान स्वयं इति न्यायेन गुरुक्त वचनम अंगीकुर्बाणाः ये तैव उत्तमाः भवन्ति एवं गुरुक्त वचनम अज्ञात्वा विना अज्ञात्वा तत्र प्रश्नमेव न कारयन्ति न किमपि अवगच्छन्ति न प्रश्नान अपि कुर्वन्ति तैव भवन्ति अधमाः अनयोः मध्यम मार्गिणः ये भवन्ति तैव माध्यमिकाः इति प्रसिद्धिः इति माधवाचार्यस्य मतमस्ति परन्तु वस्तुस्थितिः काचित् भिन्ना वर्तते ऐतिहासिकदृष्ट्या यदि पश्यामः तर्हि माध्यमिकपदस्य अर्थः मध्यममार्गानुयायिनः इति नाम मध्यममार्गः नाम न भोगमार्गः नापि योगमार्गः भोगयोगयोः मध्यममार्ग प्रतिपादनतत्त्वरा इमे माध्यमिकाः इति एतेषां नामकरणम् इति ऐतिहासिकदृष्ट्या वयं वक्तुं शक्नुमः किञ्च तत्त्वचिन्तनदृष्ट्या यदि पश्यामः तर्हि शाश्वतवाद उपनिषदुक्त शाश्वतवादः कः इत्युक्ते आत्मा परलोकादीनां नित्यत्वं यत्र स्वीक्रियते स एव शाश्वतवादः उच्छेदवाद शाश्वतवाद उच्छेदवाद इत्यनयोः द्वयोः एकांतिक विचारान् त्यक्त्वा तन्मध्यम पन्थानुयायिनः ये भवन्ति त एव माध्यमिकाः इति एतेषां प्रसिद्धिः तर्हि उच्छेदवादी इत्युक्ते यत्र मृत्युरनन्तरमपि आत्मनः सत्ता नाङ्गीक्रियते चतुर्भ्यः खलु भूतेभ्यश्च चैतन्यम् उपजायते इति चार्वाकाः यथा ते सम्भवति उच्छेदवादः अत एव शाश्वत उच्छेद इत्यनयोः द्वयोः पादयोः विचारान् त्यक्त्वा मध्यम मार्गानुयायिनः ये भवन्ति मध्यम पन्थानुयायिनः ये भवन्ति त एव माध्यमिकाः इति तत्र तत्त्वनिरूपणदृष्ट्या चिन्तयितुं शक्नुमः अत्र माध्यमिकानां यः शून्यवादः अत्र विचार्यते अत्र शून्यवादस्य प्रवर्तकः आचार्यः तत्र नागार्जुनः भवति द्वितीयशतकस्य अयम् आचार्यः तस्य कालः द्वितीयशतकं ततः अन्येष्वपि ग्रन्थेषु शून्यवादस्य आलोचनं तत्र विहितं वर्तते यथा प्रज्ञापारमिता इति ग्रन्थे रत्नकरण्ड इति ग्रन्थे इत्यादिषु ग्रन्थेषु यद्यपि शून्यवादस्य विचाराः तत्र समुपलभ्यन्ते तथापि अनेनैव आचार्येण सैद्धान्तिकरूपेण प्रामाणिकमुपस्थापनं कृतं वर्तते स्वीये तत्र स्वीय मूल माध्यमिक कारिका ग्रन्थे अतएव मूल माध्यमिक कारिका ग्रन्थे एव शून्यवादस्य तत्र बीजं तत्र निहितं वर्तते यः ग्रन्थः आचार्य नागार्जुनेन विरचितं वर्तते तत्र शून्यवादस्य संस्थापनं कथं कर्तुं शक्यते इति केचन तावद् आक्षेपयन्ति शून्यवादिनां कृते शून्यमित्युक्ते न किमपि भवति शून्यमित्युक्ते निषेधरूपमेव भवति इति युक्त्या उत्तरं तत्र प्रददाति आचार्यः नागार्जुनः यथा सुक्तिरजत उदाहरणं सर्वैरपि ज्ञातं वर्तते प्रसिद्धिरस्ति सुक्तिकायां रजतज्ञानम् अस्माकं जायते आदौ ततः यदा रजतसन्निकृष्टाः वयं भवामः तदानीं तत्र रजतस्य निषेधः तत्र सुक्तिसन्निकृष्टाः यदा भवामः तदानीं तत्र सुक्तौ रजतस्य निषेधः तत्र विज्ञायते अत एव अत्र त्रिविधाः निषेधाः प्राप्यते न केवलं रजतस्य निषेधः अपि तु त्रिविधाः निषेधाः प्राप्यते
तत्र दर्शन क्रियायाः निषेधः किमच कर्तुः निषेधः कर्मणश्च निषेधः तत्र प्राप्यते यतो हि न संबंध कारकान्वित क्रियया स्थात्वमेव वर्तते एतदेव मतं तत्र शून्यवादस्य स्थापने बलं प्रददाति अन्ये च नैयायिकादयः आचार्याः किं स्वीकुर्वन्ति एतेषां मते सम्पूर्णनिषेधः नैव स्वीक्रियते कुत्रचित् विशेषणस्य निषेधो भवति कुत्रचित् क्रियायाः निषेधो भवति यथा उदाहरणत्वेन वयं वक्तुं शक्नुमः तमसि मया घटो न दृश्यते तमसि मया घटो न दृश्यते इत्युदाहरणे दर्शनक्रियाया एव निषेधः तमः अपि विद्यमानं भवति घटः अपि तत्र वर्तते कर्तापि तत्र वर्तते परन्तु या क्रिया भवति दर्शनक्रिया तस्याः क्रियायाः अत्र निषेधः सञ्जायते अत्र अन्यद् उदाहरणं पदभ्यां गच्छति न रथेन इत्यस्मिन् उदाहरणे गमनक्रियायाः निषेधः नास्ति रथेन न गच्छति चेदपि पदभ्यां गच्छति खलु अत एव गमनक्रियायाः निषेधः अत्र नास्ति तत्र क्रियायाः निषेधः अत्र क्रियायाः निषेधः नास्ति तत्र एतेषां मते अर्धभागे विधानं भवति अर्धभागेश्च भागे च निष्ठोपि अत एव अर्धजरतीयन्याये इमे पतन्ति कः अर्धजरतीयन्यायः इत्युक्ते शरीरस्य अर्धावस्था जरायुक्ता स्यात् एवञ्च अन्यः अर्धभागः तत्र युवत्वं तत्र युवता स्यात् एवं यथा तत्र आचार्यः माधवाचार्यः स्व सर्वदर्शनसङ्ग्रहे उदाहरणं तत्र वक्ति न हि कुक्कुटस्य एकः भागः पाकाय अपरः भागः प्रसवाय त्यक्तुं शक्यते तथैव कदापि भवति वा न भवति अत एव इमे माध्यमिकाः ये भवन्ति एतादृशं मतं नाङ्गीकुर्वन्ति एतेषां मते आरोपितवस्तुनः अधिष्ठानं तत्सम्बन्ध दर्शनक्रिया द्रष्टा इत्येतेषां समेषां मध्ये एकस्य अनेकस्य वा अस्तित्वे निषेधविषयत्वेन सर्वस्यापि निषेधः बलादापतति इति शून्यवादस्य मतं नास्ति बलादापतति यदि कस्यचित् एकस्य निषेधः भवति तर्हि सर्वनिषेधः तत्र बलाद् आपतति अत एवम् इमे आचार्याः निषेधपदं शून्यस्य कृते नाङ्गीकुर्वन्ति शून्यस्य किं लक्षणम् इति तद् अग्रे तत्र वक्ष्यते एवं भिक्षुपादप्रसारणन्यायेन क्षणभङ्गाद्यविधानमुखेन स्थायित्वानुकूलवेदनीयत्व अनुगतत्व सर्वसत्यत्वभ्रमनिवर्तनेन सर्वशून्यतायामेव पर्यवसानम् अतः तत्त्वं केवलं शून्यमेव भवितुमर्हति नान्यत् किमपि शून्यवादमतानुसारेण बाह्यपदार्थस्य सत्ता नाङ्गीकृता वर्तते आन्तरपदार्थोऽपि सत्यं न भवति विज्ञानमपि सत्यं न भवति केवलं शून्यमेव सत्यं भवति अतः शून्यं किमस्ति इत्युक्ते किं शून्यम् अभावरूपमस्ति इति चेत् न न न न तथा नास्ति अत्र माध्यमिकानां यदमतं तदेव शून्यं न तु भावरूपं न अभावरूपं न च उभयरूपं भवति न चाप्यनुभयरूपं भवति न भावरूपं न अभावरूपं न उभयरूपं नापि अनुभयरूपम् इति एतादृशं वस्तु एतादृशं तत्त्वं भवति शून्यं तच्च तत्त्वम् अनिर्वचनीयं वर्तते तथा हि एतावत्पर्यन्तम् अस्माभिः यद् आलोचितं वर्तते तत्र वैभाषिकसम्प्रदायेन बाह्यार्थस्य प्रत्यक्षसत्ता स्वीकृता
तदनन्तरं योगाचारेण विज्ञानमात्रस्य सत्ता अङ्गीकृता एवं सौत्रान्तिकेन बाह्यार्थानुमेयवादस्य सिद्धान्तः तत्र प्रतिपादितः माध्यमिकानां यः अयं शून्यवादः ते तत्र शून्यवादे शून्यमेव परमं तत्त्वमिति तत्र साधितं वर्तते एषु संप्रदायेषु चतुर्षु वैभाषिक संप्रदायः तत्र हीनयाने अन्तर्भवति महायानस्य इमे त्रयः संप्रदायाः योगाचार माध्यमिक सौत्रान्तिक इति त्रयः संप्रदायाः तत्र अन्तर्भवति सर्वं च युज्यते तस्य शून्यता यस्य युज्यते सर्वं न युज्यते तस्य शून्यं यस्य न युज्यते इति माध्यमिक कारिकायां तत्र आचार्यः तत्र वक्ति अतः शून्यस्य किं स्वरूपम् इति चिन्तयामः शून्यस्य स्वरूपं वर्णयता माधवाचार्येण तत्र सर्वदर्शन संग्रहे तल्लक्षणमुच्यते तत्त्वं सदसदुभयात्मकं चतुष्कोटिभिः निर्मुक्तं शून्यमिति प्रकृते तु शून्यं न सद्रूपं भवति न असद्रूपं भवति नोभयरूपं भवति नानुभयरूपं भवति अतः अनिर्वचनीयम् तदुक्तं मूलमाध्यमिककारिकायां न सन्नासं न सदसं न चाप्यनुभयात्मकं चतुष्कोटिविनिर्मुक्तं तत्त्वं माध्यमिका विदुः नासन् न सदसन् न चाप्यनुभयात्मकं चतुष्कोटिविनिर्मुक्तं तत्त्वं माध्यमिका विदुः शून्यपदस्य कोशगत प्रचलितोऽर्थः भवति अभावः रिक्तम् असदिति शून्यवादीनां मते शून्यमभावरूपं नास्ति इदमेकं पारिभाषिकं पदमस्ति टेक्निकल् टर्म् अस्ति तेषां दर्शन शून्यवादीनां शून्यवाददर्शनस्य पारिभाषिकम् इदं पदमस्ति यस्य अभावः भवितुं नार्हति वस्तुतः अभावो भावस्य निषेधरूपः असत्यं सत्यस्य निषेधरूपं भावस्य सत्यस्य वा निषेधः कथं वा कर्तुं शक्नुयाम भगवान् तत्र गीतायां वक्ति नासतो विद्यते भावो न भावो विद्यते सतः इति तदाश्रित्य वक्ति आचार्य नागार्जुनः शून्यता सर्वदृष्टीनां प्रोक्ता निःसरिणं जनैः तेषां तु शून्यते येषां तु शून्यता दृष्टि स्थान साध्यान् बभाषिरे कथनस्य अभिप्रायः यत् शून्यं यदि अभावरूपं तर्हि कस्याभाव इति जिज्ञासा यतोहि अभावस्तु कस्यचित् भावस्य निषेधरूपो भवितुमर्हति शून्यतायाः दृष्टि शून्यता एव यदि कश्चित् अभिनिवेशवतात् शून्य दृष्टिशून्यतां शून्यता दृष्टिरिति चिन्तयति दृष्टिशून्यता शून्यता दृष्टिरिति चिन्तयति सः नष्ट प्रनष्टः भवति असाध्य एव भवति चिन्तयन्तु लौकिकम् उदाहरणमेकं तत्र ग्राहकः कश्चित् आपणं गतवान् आपणे तत्र आपणिकः पृच्छति किम् अपेक्षते इति यदि किम् अपेक्षते किं मा ददामि किम् आवश्यकमिति तर्हि यदि ग्राहकः तत्र ब्रूयात् शून्यम् अपेक्षते न किमपि अपेक्षते न किमपि ददातु इत्युक्ते सः आपणिकः किं चिन्तयति अयं मूर्खः इति चिन्तयति अत एव शून्यं न वस्तुधर्मशून्यं भवति अत एव शून्यपदस्य अर्थः यदि अभावः इति स्वीकुर्मः तर्हि तत्र लोके यस्य शून्यस्य व्यवहारः तत्र अस्माभिः कृतः वर्तते तादृशः शून्यः न भवति माध्यमिकानां पारिभाषिकमिदम् इति पदमिति मया पूर्वमेव उक्तं वर्तते वस्तुतः तत्र वस्तुधर्मशून्य तत्र शून्यं न वस्तुधर्मशून्यं धर्म स्वयमेव शून्यमिति कथयति मूलमाध्यमिककारिकः न शून्यतायाः धर्मान् शून्यान् करोति अपि तु धर्मा एव शून्याः तत्र शून्यं यदि भावरूपं स्यात् तर्हि भावस्य स्वतः प्रतिपादनं स्यात् एवं भावस्य निषेधे अभावस्यैव निषेधः स्यात् अत उच्यते भावस्य चेदप्यसिद्धिरभावो नैव सिद्ध्यति भावस्य हिन्नथा भावं ब्रुवते जनाः इति वस्तुतः शून्यवादीनां मते भावाभावयोः द्वयोरपि निषेधः एतन मते भावाभावो बौद्धिक विकल्प रूपो भवतः बुद्धेः विकल्पः भवति भावः
बुद्धेः विकल्पः भवति अभावः तर्कजालमात्रमिदं परन्तु शून्यं न तर्कयुक्तं भवति न तर्कान्वितं भवति एतत्तु तर्कातीतं वर्तते शून्यं तर्कातीतं इदं तु अनुभूतिर्ज्ञानस्य विषयः अनुभूतिज्ञानम् एव तत्र प्रवर्तते यदि काचित् प्रतिज्ञा स्यात् तत्र अत एव तस्मिन् शून्यवादे तस्मिन् शून्ये लेशमात्रमपि दोषः न भवति अत एव यदि काचित् प्रतिज्ञा स्यान् मे तत्र एव भवति दोषः नास्ति च मम प्रतिज्ञा तस्मान्नैवास्ति दोषः अत एव अत्र शून्यवादे न कश्चित् दोषः वर्तते मम कापि प्रतिज्ञा नास्ति शून्यमेव तत्त्वं भवति सत्यमेव तत्त्व शून्यं सत्यं तत्त्वम् अनिर्वचनीयमेव तत्त्वं शून्यवादेऽस्मिन् न कस्यचित् तर्कस्य अवसरः न कश्चित् विवादः वर्तते अद्वये शून्यवादे कथं वा विवादः सम्भावयितुं शक्यते यथा कुशलवैद्येन उपदिष्टम् औषधं रोगी कश्चित् सेवते चेत् न सेवते चेत् तत्र रोगिणः एव दोषः भवति न तु वैद्यस्य न वा औषधस्य तथैव शून्यतायाः अर्थम् अजानतामेव दोषः न तु शून्यतायाः न तु शून्यवादस्य दोषः इति तत्र आचार्यः तत्र वक्तुम् एवं यदि घटादीनां स्वरूपं सदिति चिन्तयामः तर्हि घटव्यापार वैयर्थ्यं भवति अर्थात् घटनिर्मातुः घटकारस्य कुम्भकारस्य वा चेष्टा व्यर्था भवति यतो हि अस्ति इति सत् यदि घटादीनां स्वरूपम् अस्ति इति चिन्तयामः तर्हि न कदापि तदुत्पत्ति सम्भावयितुं शक्यते नासतो विद्यते भावो नाभावो विद्यते सतः इति भगवता उक्तम् अत्रोच्यते माध्यमिककारिकायां न सतः कारणापेक्षा व्योमादेरिव युज्यते कार्यस्य असंभवी हेतु ख पुष्पादेरिव सतः यदि आकाशादिरिव यदि सद्वस्तुनः उत्पत्तिरावश्यकता नास्ति न वा तत्कारणस्य उत्पत्तिरावश्यकता अस्ति न तु आकाशकुसुमैव असद्वस्तुनः कारणत्वं सम्भाव्यते उभयथापि दोषः तत्र उभयगतिरिह न भवति अतः शून्यं न सद्रूपं भवति नापि असद्रूपं भवति अत एव उक्तं तत्र माध्यमिक मूलमाध्यमिककारिकायाम् अस्ति इति शाश्वतग्राह्यो नास्ति इति प्रच्छेदार्दनं तस्मात् अस्तित्व नास्तित्वे नाश्रियेत विचक्षणाः किञ्च शून्यम् उभयात्मकम् अनुभवयात्मकमपि न भवति तदुक्तं लंकावतार सूत्रे तत्र बुद्ध्या विविच्यमानानां स्वभावो नावधार्यते अतो निरपलभ्यास्ते निस्वभावाश्च दर्शिता इदं वस्तु बलायातं तद्वदन्ति विपश्चितः यथा यथार्थाश्चिन्त्यन्ते विसिद्यन्ते तथा तथा एतदेव तत्त्वं भवति शून्यमेव तत्त्वं केवलं भवति तत्त्वस्य किं लक्षणमित्युक्ते इति जिज्ञासायां तत्र आचार्यः नागार्जुनः तत्र वदति अपरोक्षानुभूति द्वारा साक्षात् कर्तुं शक्यते यद् यस्मिन् बुद्धि विकल्पादीनां विश्रान्तिर् भवति यद् प्रपञ्चैः प्रपञ्चितं वर्तते यद् अनिन्द्रियं वर्तते यद् बुद्धि विकल्पातीतं वर्तते यद् न द्वैत भावनायाः यत्र न द्वैत भावनायाः अवकाशः यद् केवलं अद्वैतमेव वर्तते तदेव सत्यं भवति तदुक्तम् अपरप्रत्ययं शान्तं प्रपञ्चैरप्रपञ्चितं निर्विकल्पमनानार्थम् एतत् तत्त्वस्य लक्षणमिति तत्र एतद् यद् शून्यं तत्त्वं प्रतिपादितं वर्तते अस्माभिः चतुष्कोटिविनिर्मुक्तमिदं तत्त्वं भवति चतुष्कोटिविनिर्मुक्तस्यास्य तत्त्वस्य तावद् सत्यत्वं तत्र वर्तते मया
सत्यम तावत् द्विविधं भवति, संवृत्ति सत्यम भवति, परमार्थ सत्यम इति भवति। संवृत्ति सत्यम किमित्युक्ते द्वे सत्ये द्विविधं सत्यम द्वे सत्ये समुपाश्रित्य बुद्धानां धर्मदेशना लोक संवृत्ति सत्यम च सत्यम च परमार्थतः मूल माध्यमिक कारिकायां उक्तं वर्तते। ये अनयोर न विजानाति विभागम सत्योर द्वयोः ते तत्त्वं विजानन्ति गंभीरं बुद्ध शासने। अतएव ये अनयोः संवृत्ति सत्यम परमार्थ सत्ययोः भेदं न जानन्ति ते वस्तुतः बौद्ध दर्शनस्य तत्त्वं अवगन्तुं नैव पारयन्ति इति। संवृत्ति नाम प्रज्ञप्ति संकेतः लोकव्यवहारः इति तदुक्तं माध्यमिक कारिका वृत्तो तत्र संवृत्ति संकेतो लोकव्यवहारः इति। संवृत्ति सापेक्ष कारणवादः परस्पर संभवनं संवृत्ति इति तत्रैव माध्यमिक कारिका वृत्तो वर्तते। सा च संवृत्ति बुद्धि विकल्पैरेव व्यवहारं साधयति अतो संवृद्धि संवृत्ति ही बुद्धिरिति निगदितम् बोधि चर्चावतारे बुद्धि संवृत्तिरुच्यते इति। बुद्धि विकल्पः एव अविद्या रूपतां प्राप्नोति। विकल्प स्वयमेवायम् अविद्या रूपतांगतः इति बोधि चर्चावतार पंचिकायां। अतः संवृत्ति ही नाम अज्ञानम्, संवृत्ति ही नाम अविद्या मूला विद्या। इयम् संवृत्ति ही आवरण विक्षेप रूपा तत्र यथा अद्वैत वेदांते अज्ञानस्य द्विविधा शक्तिर्वर्तते अविद्या अज्ञान पदेन संवृत्ति अत्र उच्यते। तत्र यथा आवरण विक्षेप शक्ति द्वयम् तत्र परिकल्पितं वर्तते तत्रापि आवरण शक्तिर्भवति विक्षेप शक्तिरपि भवति। आवरण रूपा संवृत्ति सत्वस्य वास्तविक विक्षेप रूपा संवृत्ति अन्यथा प्रतीतिं च कारयति। समन्ताद् आवरम समन्ताद् आवरम संवृत्ति अज्ञानम् मोह स्वभाव अवधारणा भी संवृत्ति सत्यम तथा ख्याति तदेव कृत्रिमम् अभूतम् व्यापयत्यर्थम् भूत मावृत्य वर्तते इति एवं तत्र उक्तं वर्तते। अतएव आवरण रूपा संवृत्ति तत्वस्य वास्तविकं स्वरूपं अवृणोति, विक्षेप रूपा संवृत्ति तत्र अन्यथा प्रतीतिं कारयति। सांवृत्तिकं यत् सत्यं भवति तत् सत्यं व्यावहारिकं भवति। यथा सप्तम त्रिविधं वेदान्ते अपि उक्तं वर्तते व्यावहारिकं पारमार्थिकं प्रातिभासिकं इति, तथैव अत्रापि द्विविधं तत्र सत्यं उक्तं तत्रापि त्रिविधं भविष्यति। तत्र सांवृत्तिकं सत्यं व्यावहारिकं भवति तस्यापि भेदद्वयं भवति लोकसंवृत्तिः मिथ्यासंवृत्तिरिति। मिथ्यासंवृत्ति तत्र प्रातिभासिकं सत्वं लोकसंवृत्तिः व्यावहारिकं सत्वं। तत्र यः एव अर्थः प्रतिपादितः वर्तते अत्र सोऽपि अर्थः प्रतिपादितः वर्तते। पारमार्थिकं सत्वं तु निर्माणस्य हेतुभूतं भवति। एतत्तु स्वसंवेद्य सत्यम् इदं भावाभाव स्वभाव परभाव एकत्वानेकत्व लक्षलक्षणादि विवर्जितं वर्तते। तदुक्तं अनिरोधम् अनुत्पादम् अनुच्छेदवशाश्वतम् अनेकार्थमनार्थमनानार्थम् अनिर्ममम् एवं तत्र मंगलश्लोके आचार्यः वदति नागार्जुनः तत्र एतादृशं पारमार्थिकं यत् सत्त्वम् अस्ति तद् सर्वलक्षण विवर्जितं वर्तते। भाव विवर्जितं अभाव विवर्जितं स्वभाव विवर्जितं परभाव विवर्जितं अत्र अष्टादश भेदाः सन्ति। एवं अष्टादश भेदानां तत्र निवृत्तिरूपं भवति इदं तत्र सत्यं परमार्थं सत्यं सत्यम्। अतः तादृशं यत् सत्यं तदेव सत्यं परमार्थं तदेव निर्माणस्य मार्गः निर्माणस्य उपायः वर्तते इति तत्र
बुद्धशासने अभिहितं वर्तते किंच प्रतित्य समुत्पादवाद एव शून्यता इति माध्यमिक कारिकायां तत्र उक्तं वर्तते तत्र तद्विषये अधिकं नैव चर्च्यते। यः प्रतित्य समुत्पाद शून्यतां तां प्रचक्ष्महे सः प्रज्ञप्तिरुत्पाद प्रतिपत् स्वैव मध्यमा इति तत्र माध्यमिक कारिकायां प्रतित्य समुत्पादवादस्य वर्णनं प्राप्यते। अत्र प्रतित्य समुत्पादवादः कार्यकारणवाद अन्येषु दर्शनेषु यथा कार्यकारणवादः तत्र प्रतिपादितः वर्तते अस्मिन् अपि दर्शने प्रतित्य समुत्पादवाद इति नाम्ना कार्यकारणवादस्य तत्र प्रतिष्ठा कृता वर्तते। तत्र इदं यत् तत्त्वं शून्यमेव तत्त्वं तत् तत्त्वं परमार्थतत्त्वं भवति तदेव निर्वाणं भवति तच्च परमार्थज्ञानेन एव निर्वाणं सम्भवति। परमार्थो हि सांवृत्तिकेन विना परमार्थ सिद्धिः न भवति। यथा जलार्थिनः कस्यचिद् जलमानेतुं तत्कृते पात्रस्य आवश्यकता वर्तते तथैव परमार्थ सत्य सिद्ध्यर्थं संवृत्ति सत्य सांवृत्तिक सत्यस्य तत्र वर्तते। यद्यपि सांवृत्तिकं व्यवहारिकं भवति प्रातिभासिकं भवति तथापि व्यवहारं अज्ञात्वा परमार्थं गन्तुं न शक्यते इति बुद्धशासने तत्र उक्तं वर्तते बुद्धन्याये तत्र उक्तं वर्तते। अत एव उक्तं व्यवहारमनाश्रित्य परमार्थो न दृश्यते परमार्थमनागम्य निर्वाणं नाधिगम्यते इति माध्यमिककारिकायां तत्र उक्तं वर्तते। अत एव निर्माणार्थं पारमार्थिक सत्यं तत्र द्वारं भवति तत्र पारमार्थिक सत्व ज्ञान प्राप्त्यर्थं तत्र सांवृत्तिकं यत् सत्यं भवति सांवृत्तिकमेव सत्यं तत्र भवति कारणं हेतुः भवति। अत एव सांवृत्तिक सत्यस्यापि आवश्यकता तत्र वर्तते। एवं क्रमेण भिक्षुपादप्रसारणन्यायेन स्थूलात् सूक्ष्मं प्रति इति नियमेन सांवृत्तिकसत्य माध्यमेन परमार्थसत्यं ततः निर्वाणम् इति दर्शनस्यास्य क्रमः। यदा पारमार्थिकं सत्यं जायते शून्यतायाः ज्ञानं भवति तदानीं संवृत्ते रविद्यायाः वा निवृत्तिर्भवति व्यावहारिकसत्यस्य निवृत्तिः तत्र सञ्जायते अविद्यायाः निवृत्तिस्तत्र सञ्जायते कल्पना जालरूपस्य संसारस्य विनाशो भवति कल्पना निवृत्तौ च अशेष कर्म क्लेशादीनां नाशः सञ्जायते एवं तत्र निर्वाणम् अधिगच्छति इति कथनस्य अभिप्रायः भवति। अस्याः शून्यतायाः विंशति तावद् रूपाणि भवन्ति अध्यात्मशून्यता बहिर्धा शून्यता अध्यात्म बहिर्धा शून्यता शून्यतायाः शून्यता महाशून्यता परमार्थशून्यता संस्कृतशून्यता असंस्कृतशून्यता अनंतशून्यता इत्यादि विंशति भेदाः तत्र वर्तन्ते। एवं शून्यं यत् तत्त्वं तत्तत्त्वं परमार्थं तत्त्वं तदेव तत्त्वं भवति सत्यं तदेव तत्त्वं भवति तद्विहाय अन्यत् सर्वमपि अतत्त्वं भवति। अत्र एकमेव वाक्यं तत्र इतोपि वक्तुम् इच्छामि यद् एतेषां शून्यवादीनां एतावत् सिद्धान्ताः वर्तन्ते तेषु अनेके सिद्धान्ताः अद्वैतवेदान्तदर्शने प्रतिफलिताः भवन्ति यतोहि इमे आचार्याः अद्वैतवेदान्त प्रवर्तकाः आचार्याः शङ्कराचार्याः पूर्ववर्तिनः भवन्ति अत एव आचार्यशङ्करस्य कृते अपि आक्षेपः तत्र भवति अयं प्रच्छन्नबोधः। तत्र बहुषु विषयेषु साम्यं यद्यपि प्रचलति तथापि अन्ततो तात्विकनिरूपणदृष्ट्या तत्र सिद्धान्ते कुत्रचित् बहुत्र वैषम्यमपि तत्र परिलक्ष्यते। अत एव तद् यद्वा भवतु नाम यद् शून्यवादः इति यः विषयः वर्तते माध्यमिकानां यः शून्यवादः भवति सः शून्यवादः अत्यन्तः उपयोगी वर्तते। तस्य शून्यवादस्य प्रतिष्ठापनेन एव भारतीयदर्शनानां प्रकृतं स्वरूपं तत्र आगतमिति अहं
चिन्तयामि इति उक्त्वा अहं भवतां समेषां पुरस्ताद् प्रणामाञ्जलिं समर्प्य अवसरं प्रदत्तवद्भ्यः सर्वेभ्यः आचार्येभ्यः प्रणामाञ्जलिं विज्ञाप्य विरमामि विस्तरात्। धन्यवादः। शून्यं किं भावरूपं उत अभावरूपं उत उभयरूपं इति नाना तर्कैः उपपाद्य अनिर्वचनीयमिदं तत्त्वं इति अमूल्यं रत्नमिदं शास्त्रोदधेः उद्धृतवद्भ्यः शास्त्राब्धि संतरणचतुरेभ्यः अस्मन्मित्रमणिभ्यः दर्शनशास्त्रनिष्णादेभ्यः नन्दिघोषमहाभागेभ्यः अनौपचारिकं कर्तव्यं विनिवेदयामि। साम्प्रतं अस्य कार्यक्रमस्य ये औपचारिकाः औपचारिकं कर्तव्यं विनिवेदयन्ति ते भवन्ति साहित्यशास्त्रनिष्णाताः स्मेराननाः अस्माकं समेषामपि प्रेरणाभूत प्रेरणास्थानीयाः आचार्याः सत्यनारायण आचार्यवर्याः। तानहं अनुरुन्धे औपचारिकं कार्तज्ञं विनिवेद्य सभामिमां सफलयन्तु इति। आचार्याः सत्यनारायण आचार्यवर्याः नमः सभायै। तत्पूर्वं सत्यनारायण सर्वेषां पक्षतः नन्दिघोषस्य कृते अस्माकं सर्वेषां साधुवादाः। कथयन्तु कथयन्तु। अनुप्रीताः वयं श्रुतमस्माभिः व्यासश्रीव्याख्यानमालायाः षट्चत्वारिंशं व्याख्यानम्। वयं सर्वे इदानीं शून्यताबादे प्रेरिताः। जीवने प्रायः साहित्यविद्यार्थिरूपेण एते अंशाः कदाचित् मया न पठिताः। कर्मपरम्परया श्रुतिपरम्परया शास्त्रचर्चापरम्परया कदाचित् श्रुतमासीत्, परन्तु अद्य यः आधारपुरुषः आयुष्मान् नन्दिघोषमहापात्रः अत्यन्तं सरलया भाषया अस्माकं पुरतः एतत् दर्शनतत्त्वं समुपस्थापितवान् इति वयं सर्वेपि धन्याः सञ्जाताः। अतः सभामर्यादा पुरस्सरम् अस्माकं मार्गदर्शकानां कृते आचार्याणां सतपतिमहोदयानां कृते प्रणतिपुरस्सरं कार्तज्ञं निवेदयामि। ये स्वागतकर्तारः अस्माकं मित्रमणयः प्रोफेसर सुकांत कुमार सेनापति महोदयः तेषां कृतेपि धन्यवाद वचनानि निवेदयामि। नन्दिघोष महापात्रः समकालिक संस्कृत दार्शनिकेषु सम्प्रति तत्र अत्यन्तं जाजुल्यमान प्रतिभारूपेण विराजते। अतः नन्दिघोष महापात्र महोदयस्य कृतेपि कार्तज्ञ वचनानि निवेदयामि। वस्तुतः अमुं कार्यक्रमं सफलीकर्तुं ये अस्माभिः सह सर्वथा सोत्साहं समुपस्थिताः भवन्ति, डाक्टर् देवव्रत बेरा महोदयः, डाक्टर् भगवान् सामन्तराय महोदयः, डाक्टर् प्रियव्रत मिश्र महोदयः, सर्वेभ्यः अहं कार्तज्ञ वचनानि विनिवेदयामि। विशेषतः बुधेश्वर षडङ्गि महोदयः अनवरतं नियमितरूपेण तत्र कथञ्चिदपि अवश्यमेव रविवासरे समुचितसमये कार्यक्रमं सञ्चाल्य अस्मान् सर्वान् भारतीय साहित्य शास्त्र प्रति प्रवर्तयति इति अहं विशेष रूपेण बुधेश्वर षडङ्गि महोदयस्य कृते कार्तज्ञ वचनानि निवेदयामि। यदा समूहपटलं पश्यन् अस्मि अद्य अनेके गुरुजनाः अत्र समुपस्थिताः आसन्, दार्शनिकाः वैयाकरणाः सर्वे अत्र अस्माकं गुरुजनाः आभारतम् अत्र समुपस्थाय अस्माकं कृते तत्र प्रोत्साहनं प्राय सर्वेभ्यः गुरुजनेभ्यः प्रणाम वचनानि निवेदयामि। एवं ये छात्राः नितराम् उपकृताः भवन्ति, वस्तुतः नेट् स्लेट् जीआर परीक्षार्थं ये प्रस्तुतिं कुर्वन्ति तेषां कृते एतादृशव्याख्यानानि अत्यन्तम् उपकारकाणि भवन्ति इति अहम् अत्र सविनयं विनिवेदयितुम् इच्छामि। अतः प्रत्यक्षरूपेण परोक्षरूपेण च सर्वेभ्यः उपस्थितेभ्यः अनुपस्थितेभ्यश्च अहम् अत्र धन्यवादवचनानि विनिवेदयामि। फेसबुक् लैव् द्वारा अपि अस्माकम् अनेके श्रोतारः भवन्ति, परवर्तिनि काले यूट्यूब् माध्यमेन अपि अस्माकम् एतादृशव्याख्यानम् अन्ये शृण्वन्ति। अतः सर्वेभ्यः व्यासश्री परिवार पक्षतः अहं पुनः पुनः धन्यवादवचनानि विनिवेदयामि।
कार्यक्रमम् अग्रे सारयन्तु इति विनिवेदयन् विरमामि। जयतु व्यासश्री ज्ञानदिव व्याख्यानमाला, जयतु संस्कृतम्, जयतु भारतम्। नमो नमः। कार्तज्ञ भणितिं समुपस्थापितवद्भ्यः आचार्येभ्यः सत्यनारायण आचार्येभ्यः परश्शतं कार्तज्ञ वचनं विनिवेद्य अग्रे शान्तिपाठ पुरस्सरं सभामिमां विसृजामः इति आचार्यान् अस्तु। मन्यः भवद्भिः श्रुतमेव यथा आचार्यैः सत्पतिमहोदयैः उक्तम्, इदानीं यावत् शून्यवादस्य परमं रहस्यं सम्यक्तया बौद्धदर्शने कुत्रचित् न सिद्धान्तितम्। यथा उक्तम् अयम् अभावः नास्ति, भावः नास्ति, उभयपदमपि नास्ति, तत्रैव शून्यतायाः स्थिति नन्दिघोषेण सम्यक्तया एव उपस्थापनं कृतम् अस्तु। सर्वेभ्यः धन्यवादाः। आगामिनि भानुवासरे अस्माकं भारतीं सेवां दृष्ट्वा मन्ये दुष्टा करुणा सचिदानन्दमिश्रमहोदयान् एव मुक्तं कृत्वा परित्यज्य गतवती। अतः ते सचिदानन्दमिश्रमहोदयाः आचार्याः वाराणास्या काशी हिंदू विश्वविद्यालयस्य आचार्याः, ते आगामिनि भानुवासरे अस्माकं पुरस्तात् उपस्थाय स्वकीयं पाश्चात्यदर्शनं परिचय इति विषयं पूररीत्य वचनामृतम् अस्मभ्यं प्रदास्यन्ति। अतः मनुरुन्धे आगामिनि भानुवासरे सचिदानन्दमिश्रवर्याणाम् एव भाषणामृतं वयं श्रुष्यामः। श्वः उत्कलपरिषत् तिरुपतिपक्षतः एव शङ्कराचार्यजयन्तिपरिपालनं क्रियते। वयं सर्वे संस्कृतशास्त्ररक्षणतत्पराः। अतः अस्माकं परमानुरोधः सर्वे वयं तत्र मिलित्वा आचार्याणां जगद्गुरूणां शङ्कराचार्याणां प्रति गभीरं श्रद्धाञ्जलिं ज्ञापयिष्यामः। इदानीं शान्तिपाठस्य कालः अस्माभिः षट्चत्वारिंशत् व्याख्यानानि समाप्तानि। अवशिष्यन्ते दर्शनशृङ्खलायां चत्वारि व्याख्यानानि। तदनन्तरम् अयं प्रियव्रतः यस्तावत् अद्य संयुक्तः सैव संयोजकरूपेण अत्र आगमिष्यति व्याकरणशृङ्खलायाः प्रारम्भः भविष्यति। तदर्थं चेष्टा प्रचलति। मन्ये दरभङ्गा विश्वविद्यालयस्य कुलपतयः आगत्य उद्बोधयिष्यन्ति। अस्तु, इदानीं शान्तिपाठस्य कालः। आचार्यः श्रीनिवास पाठिशर्माणः सन्ति अस्माकं सर्वेषां गुरवः, अपि च इदानीं तत्रैव गुरुकुलसंस्कृतमहाविद्यालये दायित्वे सन्ति उमाकान्तपण्डामहोदयः। अहम् अनुरुन्धे, इदानीं शान्तिपाठं कुर्वन्तु। पण्डासाहब् इस् रिक्वेस्टेड् टु आफर् शान्ति। ओम देव शांति अंतरिक्षम शांति पृथ्वी शांति राप शांति यो सदय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्मा शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। इदानीं विश्वकल्याणार्थं वयं सर्वे गुरुवरैः तत्पतिमहोदयैः सह एव विश्वमङ्गलप्रार्थनां करिष्यामः। सर्वे अनुमोदं कुर्वन्तु। सर्वे भवन्तु सुखिनः सर्वे सर्वे पश्यन्तु मात्रे।
शांति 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 हरि ओम तत्सत्।